अथ श्री गणेशाय नमः सुन्दरे गुणमन्दिरे करुणाकरे कमलोद्भवे सिद्धचारणपूजिति जनवन्दिते महावैष्णवे त्राहि हो मजपाहि हो मजपाहि हो महालक्ष्मी हे मभावनरत्नकोन्दन हे सिंहासन आसनी एक, एक विचित्र माणिक जोडिले मुकुटावरी ्यासि देखुनि लोपला शशि चालला गगनोदरी कुंडले श्रवणी रवि शशि मण्डला समवरतुळे डोलता हालता ती चंचले। कञ्चुकी कुचमण्डलाभर हारचम्पकरुळती पारिजातकशेवन्ती बटमुगरानी मालती पीवळा पटतो कटीतटि भरवे परी सौदामिनीहुनि तेज अधिकते शोभते उदरावरी कमुकावरमन्मथे क्षरसज्जिल्या तैशा निर्या गर्जति पदपङ्कजि किति नूपुरे निघागर्या इन्द्रचन्द्रमहेन्द्रनारद पादपङ्कज अर्पिति कुङ्कुमागुरुकस्तूरी किदरे तुज चर्चिति निर्जले तुज पूजिता भिसी कमलासनी हो ुज वर्णुमि पावगे कुलस्वामिनी तिस देवता सवे घे उ करी शामरे चिरपल्लवे तु जालिति परमेश्वरी नाम अमृतदे निरन्तरयाचकाप्रतिगिरिसुते जोडुनी करविनवितो मज हो वरदेवते सङ्कटी तुजवाचुनि मज रक्षिल अम्बिके कृष्णकेशव प्रार्थितो मज जगदम्बिके मजपावहो जगदम्बिके मजपावहो जगदम्बिके जगदम्ब जगदम्ब जगदम्